अथैकोनचत्वारिंशः सर्गः। एवमस्मि तदा मुक्तः कथञ्चित्तेन संयुगे। इदानीमपि यद्वृत्तम् तच्छृणुष्व यदुत्तरम्। राक्षसाभ्यामहन्त्वाभ्यामनिर्विण्णस्तथा कृतः सहितो मृगरूपाभ्याम् प्रविष्टो दण्डकावने। दीप्तजिह्वो महादंष्ट्रस्तीक्ष्णशृङ्गो महाबलः यचरन् दण्डकारण्यम् मांसभक्षो महामृगः। अग्निहोत्रेषु तीर्थेषु चैत्यवृक्षेषु रावण अत्यन्तघोरो व्यचरन्स्तापसांस्तान् प्रदर्शयन्। निहत्य दण्डकारण्ये तापसान् धर्मचारिणः रुधिराणि पिबंस्तेषाम् तन्मांसानि च भक्षयन्। ऋषिमांसाशनः क्रूरस्त्रासयन् वनगोचरान्। तदा रुधिरमत्तोऽहम् व्यचरम् दण्डकावनम्। तदाहम् दण्डकारण्ये विचरन् धर्मदूषकः। आसादयम् तदा रामम् तापसम् धर्ममाश्रितम्। वैदेहीम् च महाभागाम् लक्ष्मणम् च महारथम्। तापसम् नियताहारम् सर्वभूतहिते रतम्। सोऽहम् वनगतम् रामम् परिभूय महाबलम्। तापसोऽयमिति ज्ञात्वा पूर्ववैरमनुस्मरन्। अभ्यधावम् सुसङ्क्रुद्धस्तीक्ष्णशृङ्गो मृगाकृतिः। जिघांसुरकृतप्रज्ञस्तम् प्रहारमनुस्मरन्। तेन त्यक्तास्त्रयो बाणाः शिताः शत्रुनिबर्हणाः। विकर्ष्य सुमहच्चापम् सुपर्णानिलतुल्यगाः। ते बाणा वज्रसङ्काशाः सुघोरा रक्तभोजनाः। आजग्मुः सहिताः सर्वे त्रयः सन्नतपर्वणः। पराक्रमज्ञो रामस्य शठो दृष्टभयः पुरा। समुत्क्रान्तस्ततो मुक्तस्ताबुभौ राक्षसौ हतौ। शरेण मुक्तो रामस्य कथञ्चित् प्राप्य जीवितम्। इह प्रव्राजितो युक्तस्तापसोऽहम् समाहितः। वृक्षे वृक्षे हि पश्यामि चीरकृष्णाजिनाम्बरम्। गृहीतधनुषम् रामम् पाशहस्तमिवान्तकम्। अपि रामसहस्राणि भीतः पश्यामि रावण। रामभूतमिदम् सर्वमरण्यम् प्रतिभाति मे। राममेव हि पश्यामि रहिते राक्षसेश्वर। दृष्ट्वा स्वप्नगतम् राममुद्भ्रमामि विचेतनः। रकारादीनि नामानि रामत्रस्तस्य रावण। रत्नानि च रथाश्चैव वित्रासम् जनयन्ति मे। अहम् तस्य प्रभावज्ञो न युद्धन्ते न ते क्षमम्। बलिम् वा नमुचिम् वापि हन्याद्धिरघुनन्दनः। रणे रामेण युध्यस्व क्षमाम् वा कुरु रावण। न ते रामकथाकार्या यदि माम् द्रष्टुमिच्छसि। बहवः साधवो लोके युक्ता धर्ममनुष्ठिताः। परेषामपराधेन विनष्टाः सपरिच्छदाः। सोऽहम् परापराधेन विनशेयम् निशाचर। कुरु यत्ते क्षमम् तत्त्वमहम् त्वान्नानुयामि वै। रामश्च हि महातेजा महासत्त्वो महाबलः। अपि राक्षसलोकस्य भवेदन्तकरोऽपि हि। यदि शूर्पणखा हेतोर्जनस्थानगतः खरः। अतिवृत्तो हतः पूर्वम् रामेणाक्लिष्टकर्मणा। अत्र ब्रूहि यथा तत्त्वम् को रामस्य व्यतिक्रमः। इदम् वचो बन्धुहितार्थिना मया यथोच्यमानम् यदि नाभिपत्स्यसे। स बान्धवस्त्यक्ष्यसि जीवितम् रणे हतोऽद्य रामेण शरैरजिह्मगैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 49 सर्गः।